व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्धनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य चतुर्थपादस्य तत्रापि असिद्धवदत्राभात् इति सूत्रस्य विचारः चलति। अद्य एतस्मिन् विषये तत्र असिद्धवदत्राभात् इति सूत्रस्य प्रयोजन विषये विचारः चलति। यतो भाष्यकारः तत्र एकं प्रश्नम् उपस्थापितवान्, कानि पुनः अस्य योगस्य प्रयोजनानि। तत्र प्रयोजनत्वेन पूर्वं तावत् अत्र यत् प्रयोजनं दत्तमासीत् तद् वर्तते एधि शाधि इति। इणगतो तत्र क्षमताम् अत्र एधि इति प्रयोजनं वर्तते। अत्र एवं अत्र अकारस्य तत्र एत्वे सति एवं क्षमतां तावत् वदामि। तत्र पूर्वम् एधि इति प्रयोगः भवति। कथं सिद्ध्यति एधि इति प्रयोगः, एतद्विषये पूर्वं चिन्तनीयमस्ति। तत्र तावत् अत्र अस धातोः तावत् लोट लकार प्रथम पुरुषस्य एकवचने अयम् एधि इति प्रयोगः वर्तते। तत्र अस धातोः यदा लोट लकार मध्यम पुरुषस्य एकवचने सिप् इति प्रयोगः भवति, सेर्ह्य पिच् इत्यनेन सिप् इत्यस्थाने हि इति आदेशः भवति। तत्रैव घुसोरेधावभ्यासलोपश्च इति सूत्रेण अत्र हि परे अत्र अकारस्य स्थाने इत्वं भवति, अथ च सकारस्य धी च इति सूत्रेण लोपः भवति, तेन एधि इति रूपं सिद्ध्यति। यतो हि अत्र यः हकारः वर्तते तस्य अत्र धी इति आदेशः भवति। अनन्तरं स्मसोरलोपः इति तत्र अकारस्य लोपः भवति, एवं वर्तते। अत्र यतो हि एतत् सूत्रं यद् वर्तते तत्र घुसंज्ञकस्य अस्तेः एत्वं विदधाति, अत्र हि परे अभ्यासलोपश्च आभीयत्वेन अत्र
एतस्य असिद्धत्वात् अत्र हे धी इति आदेशः भवति। अत्र अनेन किं भवति यत् अत्र सकारस्य एत्वं जायते। अत्र यतोहि घोः अस्तेश्च एत्वं स्यात् हौ परे, तो अर्थात ही प्रत्ययाव्यवहित पूर्वत्व विशिष्टस्य अस घटक सकारस्य एत्वम् अत्र भवति। स्मसोर लोप इति सूत्रेण अकारस्य लोपे कृते सति एधि रूपं जायते। अत्र धी अत्र हे इत्यस्थाने धी इति आदेशः भवति। अनया रीत्या एधि इति रूपं सिद्ध्यति। अत्र एतस्य उदाहरणम् एतत् कथं भवति तद्विषये कथितमस्ति यत् आभीयत्वेन एत्वस्य असिद्धत्वात् अतो हु झलभ्यो हेर्धि अत्र झलः सकारात् परस्य ये स्थाने धी इति आदेशः भवति इत्येवं साधितम्। एवमेव शाधि इत्यत्रापि बोध्यम्। अत्र शास् इति वर्तते। अत्रापि अत्र ही इति आदेशः सिप् इत्यस्थाने भूझलभ्यो हेर्धि इत्यनेन अत्र ही के स्थाने धी इति भवति। सकारस्य अत्र लोपः जायते धी च इति सूत्रेण। तो एवं अत्र एतस्य उदाहरणत्वम् अत्र सिद्ध्यति। अधुना अत्र उदाहरणम् अत्र भवति करोतेर् हि लोप उत्वे प्रयोजनम् इति वार्तिकं वर्तते। कुरु इति रूपं क्री धातोः लोट् लकारे मध्यम पुरुषे एकवचने सिप् इति तस्य स्थाने हिति आदेशः क्रीहि इत्यवस्थायाम् अत्र किं भवति तनादिक्निभ्यः उः इत्यनेन उ प्रत्ययः भवति। तेन क्री उ हि इति रूपं जायते। अत्र उतस्य प्रयाद संयोग पूर्वात् सूत्रेण हि इत्यस्य लुक् भवति, लुक् प्राप्तः भवति। अथ च गुणः अपि प्राप्तः भवति। तो किं पूर्वं स्यात्? तो अत्र परत्वात् प्राक् गुणः भवति। उत्वाच्च प्राङ् नित्यत्वात् अत्र हि लुक् भवति, ततः उत्वं न प्राप्नोति। अत्र उत्वस्य तत्र विधानं भवति। अत्र यदा इतो गुणे कृते सति कर उ हि इत्यवस्थायाम् अतुत् सार्वधातुके इति सूत्रेण उत्तम जायते। किति किति प्रत्यय परे तेर हि इत्यस्य लोपः भवति। किति किति प्रत्याभावात् अत्र तथा न स्यात् इति कृत्वा अत्र किं भवति? अतः उत्वात् प्राग् नित्यत्वात् हि लुक् प्राप्नोति, ततः उत्तम न प्राप्त इति कृत्वा अत्र आभीयत्वात् हि लुकः असिद्धत्वात् अत्र कार्यं जायते। तो एवं रूपेण एतस्यापि विचारः अत्र भवति। तात्पर्यम् एवम् अस्ति यत् क्री उ हि इत्यवस्थायां हि लुकः प्राप्तिः गुणस्य प्राप्तिः गुणस्य च प्राप्तिर्भवति। परत्वात् पूर्वं गुणः भवति, तेन कर उ हि इति भवति। अत्र अतु सार्वधातुकत्वात् प्राक् अत्र हि लुक् प्राप्तः भवति, ततः हि लुकि उत्तम न भवितुमर्हेत्। अतः अभीयत्वात् हि लुकः असिद्धत्वात् पूर्वम् उत्तम अनन्तरं हि लुक् भवति। येन रूपेण अत्र कार्यं सिद्ध्यति। एतदपि उदाहरणं जायते। भाष्यकारः कथयति कुरु इति प्रयोजनम् एतस्य न भवितुमर्हति। एतदपि नास्ति प्रयोजनम्। व्यक्षेत् तत्र सार्वधातुग्रहणस्य प्रयोजनम्। सार्वधातुके भूतपूर्व मात्रेपि यथा स्यात् उत्तम, अर्थात सार्वधातुके भूतपूर्व मात्रेपि उत्तम भवितुमर्हति। अतः अत्र एतदुदाहरणं न भवितुमर्हति इति भाष्यकारः प्रतिपादयति। तत्र कथयति भाष्यकारः भूत सार्वधातुके भूतपूर्व मात्रेपि यथा स्यात् उत्तम इति सार्वधातुग्रहणस्य प्रयोजनं तत्र दत्तं वर्तते।
अतु सार्वधातुके इति सूत्रे तथा एतस्य प्रयोजनमत्र आयातम्। अपि च अपरं प्रयोजनम् अत्र दीयते। तास्तिलोपेण यणादेशाः अडाड्विधौ तलोप अस्तिलोप इणश्च यणादेशः अडाड्विधौ प्रयोजनम्। अत्र तकारलोपः भवति, अस्तिलोपः भवति, इणः यणादेशः भवति। अत्र उदाहरणम् एतस्य दत्तम्। यथा अकारि इति तलोपस्य, एहि इति अस्तिलोपस्य, एवं अत्र आसन आयन इति इणादेशस्य, इणश्च यणादेशः अडाड्विधौ प्रयोजनम्। कथं भवति अत्र एतानि प्रयोजनानि कथं भवन्ति तावत् विचारणीयमस्ति। यथा अत्र अकार्यते क्री धातुः भवति, अत्र लुङ्लकारः, अत्र श्रेयश्चिण् भवति, अत्र अचुणिति वृद्धौ सत्याम् अडागमः सति अकारि इति जायते। अकारित्व चीणो लोक इति तकारस्य लोपः भवति इति अत्र स्वरूपम्। अत्र किं जायते, यदा तलोपः भवति तदा लुङ् परत्वाभावात् अत्र लुङ् लङ् लृङ् शुडुदात्तैः सूत्रेण अत्र अडागमः न स्यात्। तेन अत्र अडागम प्राप्तौ सत्याम् अत्र असिद्धवदत्राभात् इत्यनेन व्यवस्थया तलोपस्य असिद्धत्वात् अत्र अडागमः भवति। एवं एतत् प्रयोजनं जायते। एहि इति विषयेपि तथैव। अत्र एहि इति यस्वरूपं वर्तते तत्र इणगतो धातोः अत्र एवं भवति। इणश्च यणादेशः अत्र अस्ति लोपः, तत्र एहि इति विषये अत्र प्रयोजनं दत्तं वर्तते। अत्र इणगतौ इति धातुः भवति। इणगतो धातोः अत्र किं जायते, अत्र लोट्लकारः मध्यम पुरुष एकवचने हि इति आदेशः भवति। अत्र अत्र किं भवति एतद्विषये अत्र चिन्तनीयम् तावत् कथयामि। जय श्री राम। एवं तत्र एतद्विषये एवमस्ति। अत्र ऐः इति रूपं वर्तते, क्षम्यताम्। अत्र ऐः इति रूपं कथं सिद्ध्यति इत्तावत् विचारणीयं वर्तते। तत्र इणगतौ इति धातुः
तस्मात् धातोः अत्र लुङ् लकारः तत्र एव अत्र एः इत्यत्र किमस्ति अत्र एतद् विषये अस्ति लोप इणलोप यणादेशः प्रयोजनम् आसन् इति पूर्वम् एतस्य विषये उच्यते आसन् इति तत्र अस् धातुः लुङ्लकारः अत्र झि प्रत्ययः झि इत्यस्थाने जकारस्य अन्त इति आदेशः भवति तो अस् अन्त इति भवति तकारस्य लोपे अस् अन् इति चिलि इत्यस्मादे अत्र अस्तिस्यो प्रक्तेः इति सूत्रेण अत्र इत्वं भवति अस्तिचो प्रक्तेः इति सूत्रेण तेन आसीत् आस्ताम् इति भवति अत्र तु अस्तिचो प्रक्तेः अपृक्तस्य इट् भवति तेन अत्र किन्तु अत्र किं जायते बहुवचने झीते अत्र अस्ति अस अन इत्यवस्थायाम् अत्र यदा अत्र अत्र एतद् विषये एवं भवति अत्र आसीत् इति भवति अत्र यदा झि प्रत्ययः आस अस अन इत्यवस्थायां चिलि चिलि इत्यस्थाने अत्र सिच् भवति सिच् इत्यत्र सकारः अवशिष्यते अत्र च स्नशोरलोपः इति सूत्रेण अकारस्य लोपः भवति अकारस्य लोपे सत्वात् अत्र आड्जादिनमिति आडागमः न भवितुमर्हेत् तं प्रबाध्य अत्र अभियत्वेन अन्य सूत्रेण अभियत्वेन अल्लोपस्य असिद्धत्वात् आड्जादिनमिति आडागमः भवति इति आसन् इति रूपम् एतस्य सिद्ध्यति आस्ताम् आसन् इति एवमेव आयन इति प्रयोगः भवति इणगतौ धातोः तत्र इणगतो धातोः अत्र आयन इति प्रयोगः तथैव अत्रापि अत्र इणगतौ धातुः लुङ्लकारः अत्र एवमेव अत्र यद् भवति तत् ऐत ऐताम आयन इति लङ्लकार क्षमताम् लङ्लकारे अत्र इणगतौ धातुः अत्र प्रथम पुरुष बहुवचने झि प्रत्यय झीत्यस्थाने जकारस्य अन इति तकारस्य लोपे अनित्यवस्थाम् इ अन इति जायते अत्र शप् भवति अधिपृथ्व्यः शपः इति शप् लुक् भवति अनन्तरम् इ अन इत्यवस्थायाम्
इको यणचित्तेन यण जायते। तो यणः विधानस्य सत्त्वात् अत्र आड्जादीनम् इत्यस्य प्राप्तिरन भवितुमर्हति। किन्तु आभीयत्वान् यणः असिद्धत्वात् आड्जादीनित आडागमे कृते सति पुनः यणि सति आयन इति रूपं सिद्ध्यति। तो एवं इणः अपि प्रयोजनं भवति, अत्र तलोपस्यापि प्रयोजनं भवति, अस्ति इत्यस्यापि प्रयोजनं भवति। तो इत्थम् एतानि प्रयोजनानि अत्र जायन्ते, असिद्धवद्भावः भवति। तो इति अण अस्त्योर यण लोपयोः अनादित्वात् आट् न प्राप्नोति असिद्धत्वात् भवति इति प्रतिपादितवान् भाष्यकारः। अत्र भाष्यकारः एतेषां प्रयोजनानां समीक्षणं विदधाति। कथयति अस्ति लोपः तावन्न प्रयोजनम्। अस्ति लोपस्य यत् प्रयोजनम् आसन् इति दत्तं तत् प्रयोजनम् एतस्य न भवितुमर्हति। कथमिति आचार्य प्रवृत्तिर्ज्ञापयति लोपात् 8 बलीयान्, लोपात् 8 बलवान् भवति, अर्थात् पूर्वम् 8 स्यात् अनन्तरो लोपः। अत्र स्नसो रल्लोपः इत्यत्र यत् तपर्करणं करोति तेन इत्थं ज्ञायते। यतोहि अत्र स्नसो रल्लोपः इत्यत्र तपर्करणेन अति इति स्वरूपावस्थायामेव तस्य अत्र लोपः भवति, स्नसोरल्लोपः अस् इत्यत्र रूपेण। अल्लोपः इत्यत्र अतलोपः न तु आकारलोपः। अनेन ज्ञायते यत् लोपात् पूर्वम् 8 भवति, अनन्तरम् अतः तत्र अकारस्य लोपः भवति। इण्यणादेशश्चापि न प्रयोजनम्। अत्र इण्यणादेशस्यापि प्रयोजनं नास्ति। यणादेशे योग विभागः करिष्यते, इणो यण भवति। ततः ऐरण्यकाच संयोगपूर्वस्य इत्यत्र ऐरण्यकाचः इति उच्यते। ऐरण्यकाचः इणः यण भवति। ततः असंयोगपूर्वस्य ऐरण्यकाच संयोगपूर्वस्य इत्यत्र छेदः अर्थात योग विभागः करणीयः भवति। इणो यण इति एकः योगः, ऐरण्यकाचो संयोगपूर्वस्य इत्यत्र ऐरण्यकाचः इति अयम् एकः योगः, असंयोगपूर्वस्य इति अपरः योगः। तो ऐरण्यकाच इत्यस्य अर्थः भवति ऐरण्यकाचः इणः यण भवति। अनेकाचः एः इणः यण भवति। असंयोगपूर्वस्य इति द्वितीयः विभागः असंयोगपूर्वस्य यण भवति। तो एवं सच यण ऐरण्यकाच इत्येव एवं अत्र एतस्य स्वरूपं जायते। तो अत्र किं भवति आयन इत्यत्र ऐरण्यकाचः इणो यण भवति। यदा एवम् उच्यते तत्र अनेकाचः एहिण भवति। अत्र तु अनेकाच नास्ति, अतः अत्र न भवति। असंयोगपूर्वस्य यण भवति ऐरण्यकाच इत्येव। अतः अत्र अनेकाचत्वाभावात् अत्र यण न भवेत्। अतः पूर्वम् अत्र आडागमः, अनन्तरम् इणो यति यणिक सति अत्र कार्यं निष्पद्यते, एवम् अत्र जायते। अतएव अत्र कैयटः एतस्य विषये समादधाति। तपर्करणस्य प्रयोजनम् आस्ताम् आसन इत्यादौ आटिकृते वर्णादाङ्गं बलीयः इति एकादेशं बाधित्वा महाभूत आकारस्य लोपः इति। यदि प्राग्लोपः स्यात् ततः अनजादित्वात् आडभावात् तलोप निवृत्तये तपरत्वं न कर्तव्यं स्यात् इति कैयटः अत्र प्रतिपादितवान्। ऐरण्यकाच इति विषये कथयति आटम अंतरेण अनेकाच इण न भवति। यावत् आडागमः न भवति तदा तावत् इण अनेकाच न भवति। फलतः तत्र यणः प्राप्तिरेव नास्ति। अतः पूर्वम् 8 भवति, 8 अनन्तरं तस्य अनेकाच्त्वात् इणो यण इति सूत्रेण अत्र यणि सति आयन इति रूपं निष्पद्यते। हेतुः इत्यादौ योग विभागमन्तरेण यणः सिद्धत्वात् आड् विध्यर्थमेव अत्र योग विभागः विज्ञायते। तेन नित्योपि यणादेशः अकृते आटि न भवति इत्येवं प्रतिपादितवान् कैयटोपि एतद्विषये। अग्रे तावत्
अत्र पुनः विचारः प्रवर्तते। उच्यते एतेषां सर्वेषाम् एकः एव परिहारः। कः? उपदेशः इति वर्तते। उपदेशः इत्यस्य अनुवृत्तिर्भवति। तत्र उपदेशावस्थायाम् एव अडाटो भवतः। अर्थात यदा इण लुङ् इत्यावस्थामेव अत्र आडागमः भवति, लुङ् लङ् धातुः। एवं अस धातुः अपि लङ् लकारः अत्र वर्तते, अस लङ् इत्यवस्थायामेव तत्र आडागमः भवति। अतः एतद् विषय सिद्धवत्राभात् इति सूत्रस्य प्रयोजनमेव नास्ति। लुङ् लङ् विषयदातः इति उपदेशावस्थायामेव जय धातुः श्री राम। प्राक् अडागमः या हलादि यः धातुः तत्र अडागमः, यश्च अजादिः तत्र आडागमः भवति। अथवा आर्धातुके इति वर्तते, आर्धातुकावस्थायामेव भवति। अथवा लुङ् लङ् लृङ् ष्वड् इति द्विलकारकः निर्देशः लुङ्गादिषु लकारादिषु इति। अर्थात लुङ्गादिषु लकारादिषु परे एव अत्र अडाटौ स्तः। तेन सर्वथा ऐज्यत औप्यत इति न सिद्ध्यति। वक्षत्ते तत् अजादीनाम् अटः सिद्धम् इति विषये इति प्रतिपादितवान् अत्र भाष्यकारः। अत्र कश्चन विचारः करणीयः। यदुक्तम् अत्र तत्रोपदेशावस्थायामेव अडाटो भवतः इति कथं सिद्ध्यति? किम् अभिप्रेत्य भाष्यकारः अत्र एवं उक्तवान्? तत्र कारणम् इत्थम् अस्ति यत् अंतरंगानपि विधीन् बाधित्वा लुङ्गादि उपदेशेव अडाटो भवतः इति एतस्य तात्पर्यं जायते। तर्हि अथवा इति कथनं किमर्थं वर्तते? अथवा आर्धातुके इति वर्तते। तद्विषयेपि किञ्चित् विचारणीयमस्ति। आर्धातुग्रहणानुवृत्ति सामर्थ्यात् अकृतेषु लादेषु लावस्थायां लब्धार्धातु संज्ञाम् अडाटो भवतः इत्यर्थः। तात्पर्यम् इत्थमस्ति यत् लडादयः ये लकाराः प्रत्ययाः वर्तन्ते ते धातुर्विहिताः तिंशित् भिन्नाः प्रत्ययाः भवन्ति। अतः आर्धातुकं शेषा सूत्रेण तेषाम् आर्धातुक संज्ञा भवति। तेन आर्धातुक संज्ञके लकारे परे एव अनयोः अडाटोः आगम विधानं भवति। अतएव अत्र कैयटः कथयति आर्धातुक ग्रहणानुवृत्ति सामर्थ्यात् अकृतेषु लादेशेषु लावस्थायां लब्धार्धातुक संज्ञायाम् अडाटो भवतः। पुनः अथवा इति कथनं यद् वर्तते लुङ् लङ् षड् इति द्विलकारकः निर्देशः इत्यस्य किं तात्पर्यं वर्तते? तस्य तात्पर्यम् अस्ति यत् अत्र विषये तावत् तत्र लकार रूपे लुङ् लङ् षड् एतेषु परे लकार रूपेषु लुङ् लङ् षड् लुङ् लङ् लृङ्षु परेषु अत्र अडागमः अडाटो भवतः इति तात्पर्यं जायते। सर्वथा ऐज्यत औप्यत इति न सिद्ध्यति इत्यस्य तात्पर्यं भवति त्रिष्वपि परिहारेषु यज्ञादीनां लावस्थायां संप्रसारणाभावात् अनजादित्वात् आटः अभावात् अट प्राप्नोति यदा एवं उच्यते। अतः अत्र सिद्धि कथं स्यात्? ऐज्यत औप्यत। ऐज्यत यत्र यज धातुः तस्मात् कर्मणि लकारः यदा भवति एवं वप धातुः तस्मात् कर्मणि लकारः भवति। तत्र कर्मणि लकारे इज्यते इज्येते इज्यन्ते उप्यते उप्येते उप्यन्ते इति भवति।
तत्र लङ् लकारे यदा इज्यत उप्यत इति भवति अत्र आड्जादीनाम् इति आडागमः भवति तेन ऐज्यत औप्यत इति सिद्ध्यति चेत् उपदेशावस्थायाम् इष्यते तर्हि तदवस्थायां तु यज् इति वप् इति स्वरूपं वर्तते धातोः तस्यावस्थाम् आटः प्राप्तिरेव नास्ति अटः एव प्राप्तिर्वर्तते तर्हि एज्यत ओप्यत इति रूपं स्यात् ऐज्यत औप्यत इति रूपं न स्यात् इति प्रश्नः भवति अतएव अत्र उच्यते त्रिष्वप्यवहारेषु यज्वादीनां लावस्थायां सम्प्रसारणाभावात् अनजादित्वात् तथा आटागमः न स्यात् अटेव प्राप्नोति इति वदति अत्र भाष्यकारेण कथितं वक्षत्ते तद् अजादीनाम् अटासिद्धम् अर्थात अत्र अजादीनाम् अट एव भवति आटस्य तत्र वृद्धिः भवति इति तात्पर्यम् अतएव अत्र उच्यते अजादीनाम् अटासिद्धमिति आटश्च इति सूत्रं तत् अटश्च इति क्रियते आटश्च इति स्थाने अटश्च इति सूत्रं क्रियते अच्छितिधिकारात् अत्र वृद्ध्यभावः तर्हि प्रश्नः भवति कथम् आयन आसन इत्यस्य सिद्धिः स्यात् तदा उच्यते यावत् एणः अस्त्योर् यण् लोपयोः कृतयोः वृद्धिर्नास्ति अन्तरङ्गत्वात् वृद्धिर्भविष्यति इति अदोष तत्रापि उच्यते एवम् अत्र इणस्त्योः यण् लोपयोः कृतयोः वृद्धिर्नास्ति यणि सति लोपे च कृते अत्र वृद्धिः न भवितुमर्हति किन्तु अन्तरङ्गत्वात् पूर्वं वृद्धिर्भवति अनन्तरं तत्र यण् अल्लोपयः लोपयोः सत्त्वात् न दोषः नानाश्रयत्वाच्च वर्णादाङ्गं बलीयः इति अत्र एतस्य प्रवृत्तिः अत्र न भवति तेन अस् अन इत्यवस्थायां वृद्धौ कृत्वा अनन्तरम् अत्र अकारस्य लोपः तेन आसन इति सिद्ध्यति तत्प्रकरणात् अकार लोपः आकारस्य लोपः न भवति एवं इणोपि वृद्धेः ऐकारस्य यण् न भवति इण इत्यत्र ए इति योग विभागात् अत्र इकारान्तस्यैव इणः यण् विधानं भवति तेन आयन इत्यत्रापि सिद्धिर्जायते एव न कश्चन दोषः तो एवं रीत्या अजादीनाम् अटासिद्धम् इत्यस्य तात्पर्यं कैयटः कथितवान् अग्रे तावत् विचारः भवति एतस्य प्रयोजनम् अपरं प्रयोजनं तस्य सूत्रस्य वर्तते अनुनासिक लोपो हि लोपयोर्ज भावश्च अनुनासिक लोपः हि लोप अल्लोपयोः ज भावश्च प्रयोजनम् आगहि इत्यत्र जहि इत्यत्र आङ्पूर्वक गम धातुः अत्र वर्तते हन धातुः इति वर्तते तेन अत्र इणादेशः इङादेश आगहि जहि इति भवति अत्र मकारस्य लोपे अत्र आगहि जहि इति भवति एवं गतः गतवान् इत्यत्रापि मकारस्य लोपः भवति अनुनासिक लोपः भवति अनुनासिक लोपे कृते जभावे च अतो हेः इति अतुलोपः प्राप्नोति पूर्वं न स्यात् किन्तु असिद्धवत्राभात् इति सूत्रेण अनुनासिक लोपस्य असिद्धत्वात् अत्र अतुलोपः इत्यस्य प्रत्ययः भवति तेन आगहि जहि इति रूपस्य सिद्धिर्जायते इति एतस्य प्रयोजनम् भाष्यकारः कथयति अनुनासिक लोपः तावत् प्रयोजनो न भवितुमर्हति कथमिति अल्लोपे उपदेशे इति वर्तते अत्र अल्लोप इति विषयः उपदेशे वर्तते अर्थात उपदेशे अतः परस्य हेर्लुक् भवति अत्र उपदेशावस्थायाम् अत नास्ति मकारस्य मकार रूपस्य अनुनासिकस्य लोपे एव अकारत्वं तत्र जायते अतः उपदेशे इत्यस्य तत्त्वात् अत्र आगहि जहि इत्यत्र न कश्चन दोषः इत्येवं समाधितवान्
अपि च यदि उपदेशे इति वर्तते अत्र पुनः प्रश्नः अत्र वर्तते समाधानस्य उपरि प्रश्नः यदि उपदेश इति वर्तते धीनुतः कृणुतः अत्र न प्राप्नुयात् तदा उच्यते अत्र दोषः नास्ति न उपदेश ग्रहणेन प्रकृतिः अभिसंबध्यते अत्र उपदेश ग्रहणे केवल उपदेशे प्रकृतेः ग्रहणे एवं न किं तर्हि आर्धातुकम् अभिसंबध्यते अर्धातुकोपदेशे यद अकारान्तम् अर्धातुकोपदेशे यद अकारान्तम् तस्य लुक् भवति एवं रूपं तात्पर्ये जायते तेन अत्र दोषः न भवति अग्रे उक्ते जहि इत्यत्र अत्र ज भावश्चापि न प्रयोजनम् हि लोपे योग विभागः करिष्यते अतो हे ततः उतश्च इति यतो हि अत्र हि लोप विधायकं सूत्रद्वयम् एकं वर्तते अतो हे इति अपरं वर्तते उतश्च प्रत्ययाद संयोग पूर्वात् इति सूत्रद्वयं वर्तते हि लोप विधायकम् तर्हि अत्र सूत्रद्वयम् आदाय अत्र योग विभागः उत्कथितः अतो हे इति प्रथमः योगः अकारात् परस्य लुक् भवति अनन्तरम् उतश्च इति वर्तते उकारात् परस्य लुक् भवति अनन्तरं तत्र प्रत्ययात् इति योग विभागः भवति प्रत्ययात् इति उभयोः शेषः प्रत्ययात् इति उभयोः सम्बन्धः भवति तेन अत्र एवं रीत्या समुदायापेक्षस्य आपेक्षणात् असंयोग पूर्वात् इत्यत्र तु भेदेन अपेक्षणात् अत्र आनन्तर्यात् उतः इति संबध्यते न तु अतः केवल उतः इत्यस्य सम्बन्धः भवति तेन अत्र न कश्चन दोषः प्रयोग सिद्धिरपि भवितुमर्हति इति भाष्यकारः आह अत्र एतद्विषये प्रश्नः जायते अथ किमर्थम अनुनासिक लोपः हि लोपात् हि लोपाल्लोपयोर्जभावश्च इत्युच्यते अर्थात एतद्वार्तिकं यत् प्रयोजन रूपेण दत्तम अनुनासिक लोपे हि लोपाल्लोपयोर्जभावश्च एतस्य एवं रूपेण कथनस्य का आवश्यकता अनुनासिक लोप जभावावल्लोप हि लोपयोः इति वार्तिकस्य स्वरूपं भवेत् इति भाष्यकारः अत्र वार्तिक स्वरूपं अत्र परिष्करोति कथयति अनुनासिक लोपो हि लोपाल्लोपयोर्जभावश्च इति इत्यस्य स्थाने अनुनासिक लोप जभावावल्लोप हि लोपयोः इति अत्र कथितं स्यात् अर्थात अनुनासिक लोप जभावौ अल्लोप हि लोपयोः अनुनासिक लोप जभावौ एवं रूपेण तस्य रूपं स्यात् तेन किं स्यात् अथ एतत् कथनं किमर्थं वर्तते तदा उच्यते संख्यात एवं कथितं वर्तते तेन संख्यातानुदेशः मा भूत् अर्थ अनुनासिक लोपो हि लोपे प्रयोजयति यतो यदा नासिक लोपः भवति तदा हि लोपस्य प्राप्तिर्भवति यथा मंडूकिताभि आगहि रोहिदश्वश्च इहागहि मरुद्भिरग्न आगहि अत्र आगहि इति प्रयोगः वर्तते सर्वत्र अत्र अनुनासिक तत्र गम खटकस्य मकारस्य अनुनासिकस्य लोपे सति अत्र अतो हे इति अत्र हि लोपस्य प्राप्तिर्जायते तो संख्यातानुदेशः मा भूत् एतदर्थम् अयं न्यासः क्रियते संख्यातानुदेशः इत्यस्य किं तात्पर्यं भवति किमर्थम् एतत् उक्तम् इति विषये तावत् कैयटः प्रतिपादयति
कथयति यत् कैयटः यद्यपि प्रयोजनाख्यान परत्वात् वाक्यस्य यथा संख्याभावः तथापि कमस्यान्यत्र व्यवस्था हेतुत्व दर्शनात् इहापि तदाशंका स्यात् तन्निवारणायैव अयं निर्देशः कृतः वर्तते। अत्र प्रत्ययात् इत्यस्य उभयोः शेषत्वात् अत्र लुगभावः सिद्ध्यते। अर्थात् प्रत्ययात् इति इत्यस्य सत्वात् अत्र न भवति, अप्रत्ययात्। अर्थात् अत्र यत् सूत्रं वर्तते उतश्च प्रत्ययादा संयोगपूर्वात् इति सूत्रं यद् वर्तते तद्विषये अत्र एवमस्ति। तत्र यत् कथितमस्ति एतद्विषये कथयामि तावत्। असंयोगपूर्वः यः प्रत्ययः प्रत्ययाकारः तदन्तात् अंगात् परस्य हेर्लुक् भवति। असंयोगपूर्वः यः प्रत्ययोकारः प्रत्यय संबंधी यः उकारः तदन्तात् अंगात् परस्य हेर्लुक् भवति इति एतस्य कथनस्य तात्पर्यम् अत्र वर्तते। अत्र अतो हे इत्यस्यापि तथैव तात्पर्यम्। अत्र उच्यते यद्यपि अत्र प्रयोजनाख्यान परत्वात् वाक्यस्य यथा संख्याभाव तथापि अत्र क्रमस्य अन्यत्र व्यवस्था हेतुत्व दर्शनात् इहापि तदाशंका स्यात् इत्तन्निवारणाय एवं निर्देशः कृतः। अत्र अकारात् प्रत्ययात् परस्य एवं तत्र उकारात् प्रत्ययात् अकारात् प्रत्ययात् परस्य अतश्च अतो लोप इत्यत्र प्रत्यय भूतात् अकारात् परस्य अत्र आगहिते ग घटकः यः आकारः स प्रकृति घटकः आकारः न तु प्रत्यय घटकः आकारः। अतः तथा परस्य हेर्लुक् न भवति इति तात्पर्यम् आगहित्यत्र। अत्राय प्रत्यात् इत्युभयोः शेषत्वात् लुगभावः सिद्ध्यति इति कैयटः अत्र प्रतिपादितवान्। एवं अत्र उदाहरणानि अपि दत्तानि सन्ति। अनुनासिक लोपो हि लोपे प्रयोजति मंडूकिताभिः आगहि रोहितश्व इह आगहि मरुद्भिरग्न आगहि। अत्र न भवति लोपः यतोहि अत्र प्रकृति घटकः आकारः वर्तते न तु प्रत्यय घटकः, तस्मात् परस्य लोपः न भवति। कथमिति यतोहि अत्र उतश्च प्रत्याद संयोग पूर्वात् इत्यत्र प्रत्ययात् इति यत् पदं वर्तते तस्य संबंधः यथा उतश्च इत्यनेन भवति तथैव अतः इत्यनेनापि भवति इति प्रतिपादितम्। इत्थम् अत्र विचारः वर्तते। अपरं प्रयोजनं वर्तते संप्रसारणमवर्ण लोपे प्रयोजनम्। अत्र मघवत् शब्दः वर्तते। अत्र शस् प्रत्यय भवसंज्ञायां जातायाम् अत्र मघवन इति शब्दे अत्र संप्रसारणं भवति। संप्रसारणे पूर्वरूपे सकृते सति मघोनः इति रूपं जायते। मघोनः पश्य, मघोना मघोने। अत्र संप्रसारणे कृते यस्य इति लोपः प्राप्नोति असिद्धत्वान्न भवति इत्युक्तं वर्तते। तत्र मघम् अस्ति अस्य। अत्र छन्दसीव वनिपौ इति सूत्रेण वनि प्रत्ययः। असिद्धं बहिरंगम् अन्तरंगे इति परिभाषायाः अत्र परिभाषया संप्रसारणस्य असिद्धत्वं न भवति। एषा परिभाषा वः ऊठ् इत्यत्र गापितत्वात् आभाच्छास्त्री अर्थात आभीया वर्तते। तत्र प्रवर्तनायाम् अकार लोप संप्रसारणयोः अत्र असिद्धत्वात् अंतरंग बहिरंग युपत् अनुपस्थानात् अत्र नाजानन्तर्ये इति प्रतिषेधात् वा
एषा परिभाषा अत्र न प्रवर्तते इत्युक्तमस्ति। फलतः अत्र मघोनः इत्यत्र किं भवति यत् अत्र यस्य इति यः लोपः प्राप्नोति तत् सलोपः अत्र अभियत्वात् असिद्धत्वात् न भवति इति अत्र प्रतिपादितम्। भाष्यकारः एतस्याः प्रयोजनस्य खण्डनं विदधाति। सः कथयति नैतदस्ति प्रयोजनं वक्ष्यत्येतद् मघवनः शब्दः अव्युत्पन्नं प्रातिपदिकम् न तु व्युत्पन्नं वर्तते, अतः तत्र यस्य इति लोपस्य प्राप्तिरेव नास्ति इति अनया रीत्या तत् समाधानं कृतम्। अत्र अव्युत्पन्नम् इति प्रतीकमादाय कैयटापि प्रतिपादयति तद्धिते विधीयमानः अकारलोपः न भवति व्यवाश्रयत्वात् असिद्धत्वमपि न स्यात् इति अव्युत्पत्ति पक्षे एव आश्रणीयः इत्येवं रूपेण अत्र प्रतिपादितवान्। तो इत्थम् अत्र एतेषां तत्र प्रयोजनानां विचारः अत्र वर्तते। अग्रेपि असिद्धवत्राभात् एतस्य प्रयोजनानि कथितानि सन्ति, येषां विवेचनं पुनः वयं करिष्यामः। अद्य अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।